श्रीगणेशाय नमः। श्रीबुधकवचम्। अस्य श्री बुधकवचस्तोत्रमहामन्त्रस्य कात्यायन ऋषिः, अनुष्टुप् छन्दः, बुधो देवता, यं बीजं, क्लीं शक्तिः, ॐ कीलकं। मम बुधग्रहप्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम्। बुधपुस्तकहस्तश्च कुङ्कुमस्य समद्युतिः, बुधं ज्ञानमयं सर्वं कुङ्कुमाभं चतुर्भुजम्, खड्गशूलगदापाणिं वरदाङ्कितमुद्रितं, पीताम्बरधरं देवं पीतमाल्यानुलेपनम्, वज्राद्याभरणं चैव किरीटमुकुटोज्ज्वलं, श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणम्। कवचम्। बुधः पातु शिरोदेशं सौम्यं पातु च फालकम्, नेत्रे ज्ञानमयः पातु श्रुतिः पातु विदुद्भव, घ्राणं गन्धधरा पातु भुजौ पुस्तकभूषितः, मध्यं पातु सुराराध्य पातु नाभिं खगेश्वरः, कटिं कालात्मजा पातु उरु पातु सुरेश्वरः, जानुनी रोहिणी शूनु पातु जङ्घे फलप्रदा, पादौ बाणाशनः पातु पातु सौम्योऽखिलं वपुः। एषोऽपि कवचः पुण्या सर्वोपद्रवशान्तिदा, सर्वरोगप्रशमनः सर्वदुःखनिवारका, आयु आरोग्यशुभदा पुत्रपौत्रप्रवर्धना। यः पठेत् कवचं दिव्यं शृणुयाद्वा समाहितः, सर्वान् कामान् वाप्नोति दीर्घमायुश्च विन्दति। बुधः पातु शिरोदेशं सौम्यः पातु च फालकम्, नेत्रे ज्ञानमया पातु श्रुतिः पातु विदुद्भव, घ्राणं गन्धधरा पातु भुजौ पुस्तकभूषिता, मध्यं पातु सुराराध्य पातु नाभिखगेश्वर, कटिं कालात्मजा पातु उरु पातु सुरेश्वर, जानुनी रोहिणी सूनु पातु जङ्घे फलप्रदः, पादौ बाणाशना पातु पातु सौम्योऽखिलं वपु। एषोऽपि कवचः पुण्या सर्वोपद्रवशान्तिदा, सर्वरोगप्रशमना सर्वदुःखनिवारका, आयु आरोग्यशुभदा पुत्रपौत्रप्रवर्धना। यः पठेत् कवचं दिव्यं शृणुयाद्वा समाहितः, सर्वान् कामान् वाप्नोति दीर्घमायुश्च विन्दति। बुधः पातु शिरोदेशं सौम्यः पातु च फालकम्, नेत्रे ज्ञानमया पातु श्रुतिः पातु विदुद्भव, घ्राणं गन्धधरा पातु भुजौ पुस्तकभूषिता, मध्यं पातु सुराराध्या पातु नाभिं खगेश्वर, कटिं कालात्मजं पातु उरु पातु सुरेश्वर, जानुनी रोहिणी शूनु पातु जङ्घे फलप्रदा, पादौ बाणाशना पातु पातु सौम्योऽखिलं वपु। एषोऽपि कवचः पुण्या सर्वोपद्रवशान्तिदा, सर्वरोगप्रशमना सर्वदुःखनिवारका, आयुरारोग्यशुभदा पुत्रपौत्रप्रवर्धना। या पठेत् कवचं दिव्यं शृणुयाद्वा समाहितः, सर्वान् कामान् वाप्नोति दीर्घमायुश्च विन्दति। बुधः पातु शिरोदेशं सौम्यः पातु च फालकम्, नेत्रे ज्ञानमयः पातु श्रुति पातु विदुद्भव। घ्राणं गन्धधरा पातु भुजो पुस्तकभूषिता। मध्यं पातु सुराराध्या पातु नाभिं खगेश्वर। कटिं कालात्मजा पातु उरु पातु सुरेश्वर। जानुनी रोहिणी सूनु पातु जङ्घे फलप्रद। पादौ बाणासना पातु पातु सौम्योऽखिलं वपुः। एषोऽपि कवच पुण्य सर्वोपद्रवशान्तिद। सर्वरोगप्रशमनः सर्वदुःखनिवारक। आयुरारोग्यशुभद पुत्रपौत्रप्रवर्धन। य पठेत् कवचं दिव्यं शृणुयाद्वा समाहिता। सर्वान् कामान् वाप्नोति दीर्घमायुश्च विन्दति। बुधा पातु शिरोदेशं सौम्या पातु च फालकं। नेत्रे ज्ञानमया पातु श्रुति पातु विदुद्भव। घ्राणं गन्धधरा पातु भुजो पुस्तकभूषिता। मध्यं पातु सुराराध्या पातु नाभिं खगेश्वर। कटिकालात्मजा पातु उरु पातु सुरेश्वर। जानुनी रोहिणी सूनु पातु जङ्घे फलप्रद। पादौ बाणासना पातु पातु सौम्योऽखिलं वपुः। एषोऽपि कवच पुण्य सर्वोपद्रवशान्तिद। सर्वरोगप्रशमन सर्वदुःखनिवारक। आयुरारोग्यशुभद पुत्रपौत्रप्रवर्धन। य पठेत् कवचं दिव्यं शृणुयाद्वा समाहितः। सर्वान् कामान् वाप्नोति दीर्घमायुश्च विन्दति। बुधा पातु शिरोदेशं सौम्या पातु च फालकं। नेत्रे ज्ञानमया पातु श्रुति पातु विदुद्भव। घ्राणं गन्धधरा पातु भुजौ पुस्तकभूषिता। मध्या पातु सुराराध्या पातु नाभि खगेश्वर। कटिं कालात्मजा पातु उरु पातु सुरेश्वर। जानुनी रोहिणी सूनु पातु जङ्घे फलप्रद। पादौ बाणासना पातु पातु सौम्योऽखिलं वपुः। एषोऽपि कवच पुण्य सर्वोपद्रवशान्तिद। सर्वरोगप्रशमन सर्वदुःखनिवारक। आयुरारोग्यशुभद पुत्रपौत्रप्रवर्धन। य पठेत् कवचं दिव्यं शृणुयाद्वा समाहिता। सर्वान् कामान् वाप्नोति दीर्घमायुश्च विन्दति। बुधा पातु शिरोदेशं सौम्यं पातु च फालकं। नेत्रे ज्ञानमया पातु श्रुति पातु विदुद्भव। घ्राणं गन्धधरा पातु भुजो पुस्तकभूषिता। मध्यं पातु सुराराध्या पातु नाभिं खगेश्वर। कटिं कालात्मजा पातु उरु पातु सुरेश्वर। जानुनी रोहिणी सूनु पातु जङ्घे फलप्रद। पादौ बाणासना पातु पातु सौम्योऽखिलं वपुः। एकोऽपि कवच पुण्य सर्वोपद्रवशान्तिद। सर्वरोगप्रशमन सर्वदुःखनिवारक। आयुरारोग्यशुभद पुत्रपौत्रप्रवर्धन। य पठेत् कवचं दिव्यं शृणुयाद्वा समाहिता। सर्वान् कामान् वाप्नोति दीर्घमायुश्च विन्दति। बुधा पातु शिरोदेशं सौम्यं पातु च फालकं। नेत्रे ज्ञानमया पातु श्रुति पातु विदुद्भव। घ्राणं गन्धधरा पातु भुजो पुस्तकभूषिता। मध्यं पातु सुराराध्या पातु नाभिं खगेश्वर। कटिं कालात्मजा पातु उरु पातु सुरेश्वर। जानुनी रोहिणी सूनु पातु जङ्घे फलप्रद। पादौ बाणासना पातु पातु सौम्योऽखिलं वपुः। एषोऽपि कवच पुण्य सर्वोपद्रवशान्तिद सर्वरोगप्रशमनः सर्वदुःखनिवारकः आयुरारोग्यशुभदा पुत्रपौत्रप्रवर्धन। यः पठेत् कवचं दिव्यं शृणुयाद्वा समाहितः सर्वान् कामान् वाप्नोति दीर्घमायुश्च विन्दति। इति श्री ब्रह्मवैवर्तपुराणे बुधकवचं सम्पूर्णम्।